उपादितवान् इति आञ्जनेयस्य मुख्यलक्षणं। धृतिः धैर्यं दृष्टिः लक्ष्यं मतिः आलोचनं दृष्टिः मतिर्दाक्ष्यं सामर्थ्यं एवं सामर्थ्येन चतुरः विघ्नान् सर्वान् अपनीतवान्। तदानीम् एका आगता लङ्कानगरस्य माता लङ्कानगरदेवता लङ्कानगरदेवतायाः श्मश्रूणि सन्ति। लङ्कानगरदेवतायाः श्मश्रूणि सन्ति। आञ्जनेयः आगतः बहु लघुरूपेण आगच्छति, बिडालरूपेण आगतः। बिडालरूपेण आगत्य एषः आञ्जनेयः शनैः गन्तुमिच्छति। रे रे बलेन वदतु रे अमायकलङ्का गोपालकृष्ण జాగ్రత్త కొట్టున్నారు గుద్దుప్పుడు లంకిని मम ब्रह्मणः शापः ज्ञातः अहं यदा भवता पीडिता भवामि तदा लङ्काराज्यं नश्यति। इदानीं अहं भवता पीडिता लङ्काराज्ये सर्वत्र गच्छतु। अस्तु इदानीं गच्छतु। इदानीं सर्वत्र गच्छति। आञ्जनेयस्य स्वेच्छा तत्र आगच्छति। कुत्र अस्ति सीता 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 अन्वेषणं करोति हनुमान् अन्वेषणं करोति हनुमान् कुत्र अस्ति सीता कुत्र अस्ति सीता कुत्र अस्ति सीता कुत्र अस्ति सीता अन्वेषणं करोति हनुमान् अन्वेषणं करोति हनुमान् अत्र पश्यति सीता नास्ति तत्र पश्यति सीता नास्ति विमाने पश्यति सीता नास्ति भोजनशालायां पश्यति सीता नास्ति पश्यति सीता नास्ति कुत्र अस्ति अशोकवनस्य उपरि एषः एकः अशोकवृक्षः एषः अशोकवृक्षः अशोकवृक्षस्य उपरि अत्र चिन्तां तदनन्तरं तत्र राक्षस्यः एका राक्षसी आगच्छति बाबोय్ अम्मो इति वदतु रावणस्य आज्ञा आगच्छतु हे सीते मम वचनं शृणु हे सीते मम वचनं शृणोतु रावणस्य वशः भवतु न हे सीते रावणस्य वशः भवतु सम्यक् भोजनं भवति अधिकारः भवति न अहं नेष्यामि
हे सीते अन्य राक्षसी हे सीते सीते भवती पापं करोति पापं करोति रावणस्य क्रोधः भवति भवति जाग्रत्ता एकमासाभ्यन्तरे भवती नाङ्गीकरोति तर्हि भवतीं पश्यन् करोमि अहं नैव शृणोमि नैव शृणोमि केवलमित्या तदनन्तरम् एकः आञ्जनेयः आगतः अत्रैव भवान् उपरि वृक्षः एषः वृक्षस्य उपरि పైకెక్కదులు చాలు वृक्षस्य उपरि आञ्जनेयः कृतवान् आञ्जनेयः वृक्षस्य उपरि स्थित्वा सीतां पश्यति बहु पीडां जनयन्ति राक्षस्यः किं करोमि शनैः आगतः अहं कया भाषया भाषणं करोमि रावणवत् भाषणं करोमि वा सामान्य भाषणं करोमि रावणवत् भाषणं करोमि तर्हि सीता भयं प्राप्नोति अतः रावणवत् भाषणं न करोमि अहं सामान्य भाषां करोमि तत्रैव दशरथः महाराजः तस्य तिस्रः भार्याः दशरथः महाराजः अयोध्यां पालयति तस्य तिस्रः भार्याः कौसल्याः पुत्रः रामः कैकेय्याः पुत्रः भरतः पट्टाभिषेके काले जाते दशरथः पट्टाभिषेकं कर्तुमिच्छवान् सदा तु कैकेयी आगता राम अरण्यं गच्छ इति आज्ञां कृतवती महारामः कुत्र अस्ति रामः सीतायाः अन्वेषणं करोति पापं सीता रावणस्य आलये अशोकवृक्षस्य अधः राम इति स्मरणं करोति रामो रक्षतु रामः रामो रक्षतु रामः आगच्छतु रामः बाबू आगतः किं करोम्यहम् इति चिन्तनं करोति एतद् वचनं श्रुत्वा अरे कः रामायणं वदति अम्बा अहं भवान् कः अहम् आञ्जनेयः वायुपुत्रः भवान् सुतः ओहो भवान् वा भवती वा अस्तु रामः कथमस्ति सम्यक् अस्ति रामः रोदनं करोति वा आं रोदनं करोति सीता इति वदति राम सीता राम इति वदति रामः सीता इति वदति एवं चिन्तनं करोति तदनन्तरम् अस्तु इदानीं किमपि अस्ति वा किमपि चिह्नम् अस्ति वा
अस्ति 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 अङ्गुलीयकम् एका माता अङ्गुलीयकं दत्तवती स्वर्णाङ्गुलीयकम् एवं दर्शयति आहा आहा राम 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 सीते भवती अपि एकां मुद्रां ददातु मम समीपे चूडामणिः अस्ति चूडामणिं ददातु चूडामणिं ददातु जय बोलो सीतारामचंद्र भगवान की जय। मम किञ्चित् क्षुधा भवति सर्वेषां क्षुधा भवति अतः किञ्चित् अनुमतिं ददातु अस्तु सीतायाः अनुज्ञां स्वीकृत्य उत्तरं ददातु तस्य उपरि एवं उल्लङ्घ्य जयत्यति बलो रामः लक्ष्मणस्य महाबलः राजा जयति सुग्रीवः राघवेणाभिपालितः रासोऽहं कौसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कां अभिवाद्य च मैथिलीं समृद्धार्थः गमिष्यामि विशतां सर्वरक्षसां एवं वनभञ्जनं कृतवान् तदनन्तरं रावणस्य सेवकाः आगताः आगच्छतु रावणस्य सेविका आञ्जनेयस्य రావణాసురుడు ఉన్నాడు కదండి అక్కడ ఇప్పుడు వచ్చింది వాలం వచ్చింది ఇప్పుడు జయత్యతి బలో రామ అను గట్టిగా अहं वदामि मम आसनं नास्ति मम पुच्छमेव आसनं करोमि దాని మీద కూర్చి ఇప్పుడు आसनं भवति उपरि एवं సరిపోయాడు अहं रामदासः अहं भवान् सीतां त्यजतु नो चेत् रामः आगच्छति లంకాం వినాశయతి రే कः अस्ति अत्र अहमस्मि महाराजा ఎవరక్కడ అంటే अहमस्मि महाराजा एतस्य पुच्छं दहतु गत्वा అందించండి రామ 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 వీళ్ళందరూ అన్ని జడించు రామ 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 మొత్తం నిజం అడిజు रावणाय जयोस्तु
రావణాయ జయోస్తు ఇప్పుడు కరెక్ట్ రామాయ జయోస్తు రావణాయ జయోస్తు రామాయ జయోస్తు సర్వం జరోస్తు సర్వం ధారణ జరోస్తు రామాయ జయోస్తు సంఖ్యాలయం సర్వం మొత్తం అందించలే అప్పుడే రావణాయ నమో నమః రామాయ నమః రామాయ నమః రామాయ నమః రామాయ రామాయ నమః నమః రామాయ నమః ఏవం లంకాం సర్వం దగ్ధవాన్ తదనంతరం सर्वेपि आगत्य वानराणां सकाशे उक्त्वा एवं जातम् अतः रामः अवश्यं विजयं प्राप्स्यति भयं न कुर्मः वयं सर्वेपि इति दधि मुखस्य वनं दत्तं मधुवनं किं वनं मधुवनं वयं सर्वेपि मधुवनं गच्छामः तत्र यथेष्टं मधु पिबामः ओ मधु मधु राम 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 सम्यक् अस्ति मधु मधु सम्यक् अस्ति